இல்லையா, அது என்கிட்ட கொடுத்துருங்க. அது என்கிட்ட கொடுத்துருங்க. பாக்கி புத்தகம் இது ரெண்டு புக்கு இருக்குது. ஆதாரத்தை பூஜை பண்ணிடணும். வண்ணபூர்ணேஸ்வரி கலசத்தில். अस्मिन् कलशे अन्नपूर्णेश्वरीं ध्यायामि, वरुणं ध्यायामि, वरुणाय नमः। सकलाराधनैः स्वर्चिदं पुष्पतटेन अर्काभाम् अरुणां व्रतव्रतम् आनन्दपूर्णां मुक्ताहारे विडितां कुजवरां नम्रां कासा सकाञ्चे गुणां देवीं दिव्यरसान्नपूर्णरसकरकाम् अम्बोजदर्वीकरां ध्यायेत् शङ्करवल्लभां त्रिनयनाम् अम्बां प्रलम्बालकाम्। अस्मिन् कलशे अन्नपूर्णेश्वरीं ध्यायामि, अन्नपूर्णेश्वरीम् आवाहयामि, अन्नपूर्णेश्वरी नमः। सकलाराधनैः स्वर्चिदं महाविष्णुं ध्यायामि, महाविष्णुवे नमः आवाहयामि। इदं चक्रमे त्रेधानन्ददेवतं समूढपश्यभागं सुरे विष्णोरराडं विष्णोः पृष्ठं विष्णो स्मत्रयस्त्वा विष्णो अस्य विष्णो ध्रुव वैष्णव विष्णवे त्वाम्। अस्मिन् कलशे श्रीभूनिराजमेन महाविष्णुं ध्यायामि, महाविष्णुम् आवाहयामि, महाविष्णवे नमः। ओम अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः, केशवाय नमः, नारायणाय नमः, ओम माधवाय नमः, ओम गोविन्दाय नमः, विष्णवे नमः, श्रीमते महाविष्णवे नमः। समस्तोपचार पूजां समर्पयामि। सकलं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनदर्शं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम श्रीमते महाविष्णवे नमो नमः। ओम अच्युताय नमः, ओम अतीन्द्रियाय नमः, ओम अनादिधनाय नमः, ओम अनिरुद्धाय नमः, ओम अमृताय नमः, ओम अरविन्दाय नमः, ओम अश्वत्थाय नमः, आदित्याय नमः, आदिदेवाय नमः, आनन्दाय नमः, ईश्वराय नमः, उपेन्द्राय नमः, एकस्मै नमः, ओजस्तेजोद्युतिकराय नमः, कुमुदाय नमः, प्रतिज्ञाय नमः, कृष्णाय नमः, केशवाय नमः, क्षेत्रज्ञाय नमः, गदाधराय नमः, रणध्वजाय नमः, गोपतये नमः, गोविन्दाय नमः, गोविताम्पतये नमः, चतुर्भुजाय नमः, चतुर्व्यूहाय नमः, जनार्दनाय नमः, ज्येष्ठाय नमः, ओम ज्योतिरादित्याय नमः, ज्योतिषे नमः, ताराय नमः, दमनाय नमः, दामोदराय नमः, दीप्तमूर्तये नमः, दुःस्वप्ननाशनाय नमः, देवकीनन्दनाय नमः, धनञ्जयाय नमः, ओम नन्दिने नमः, ओम नारायणाय नमः, ओम नरसिंहवशे नमः, ओम पद्मनाभाय नमः, पद्मने नमः, पद्मेश्वराय नमः, पवित्राय नमः, ओम प्रद्युम्नाय नमः, ओम प्रणवाय नमः, ओम पुरंदराय नमः, ओम पुरुषाय नमः, ओम पुंडरीकाक्षाय नमः, बृहद्रूपाय नमः, ओम भक्तवत्सलाय नमः, ओम भगवते नमः, ओम मधुसूदनाय नमः, महादेवाय नमः, ओम महामायाय नमः, ओम माधवाय नमः, ओम मुक्तानां परमागते नमः, ओम मुकुन्दाय नमः, यज्ञगुह्याय नमः, यज्ञपते नमः, यज्ञाय नमः, यज्ञांगाय नमः, यज्ञाय नमः, रामाय नमः, लक्ष्मीपतये नमः, लोकाध्यक्षाय नमः, ओम लोहिताक्षाय नमः, ओम वरदाय नमः, ओम वर्धनाय नमः, ओम वरारोहाय नमः, ओम सुप्रदाय नमः, ओम सुमने नमः, व्यक्तरूपाय नमः, ओम वामनाय नमः, ओम वायुवाहनाय नमः, ओम विक्रमाय नमः, विष्णवे नमः, ओम विश्वक्षेनाय नमः, ओम मृदोदराय नमः, ओम वेदविदे नमः, वेदांगाय नमः, ओम वेदाय नमः, वैकुंठाय नमः, ओम शरणाय नमः, ओम शान्ताय नमः, सार्वधन्वने नमः, शाश्वतस्थानवे नमः, स्खण्डिने नमः, शिवाय नमः, श्रीधराय नमः, ओम श्रीनिवासाय नमः, ओम श्रीमते नमः, ओम शुभांगाय नमः, श्रुतिसागराय नमः, संकर्षणाय नमः, ओम सदायोगिने नमः, ओम सर्वतोमुखाय नमः, ओम सर्वेश्वराय नमः, ओम सहस्राक्षाय नमः, ओम स्कन्दाय नमः, ओम साक्षिणे नमः, सुदर्शनाय नमः, ओम सुरानन्दाय नमः, सुलभाय नमः, सूक्ष्माय नमः, हरये नमः, ओम हिरण्यगर्भाय नमः, हिरण्यनाभाय नमः, ओम ऋषिकेशाय नमः, ओम श्री महाविष्णवे नमः। स्तोत्र यथेष्ट नामाक्षर पूजां समर्पयामि। ओम श्रीमते अन्नपूर्णेश्वर्यै नमः। ओम अन्नपूर्णाय नमः, ओम शिवाय नमः, ओम देव्यै नमः, ओम भीमाय नमः, ओम पुष्टी नमः, ओम सरस्वती नमः, ओम सर्वज्ञाय नमः, ओम पार्वती नमः, ओम दुर्गाय नमः, ओम सर्वाण्यै नमः, शिववल्लभाय नमः, वेदवेद्याय नमः, ओम महाविद्याय नमः, विद्यादात्रे नमः, ओम शारदाय नमः, कुमार्यै नमः त्रिपुरायै नमः भालायै नमः लक्ष्मी नमः ओं श्रियै नमः ओं भयहारिण्यै नमः ओं भवान्यै नमः ओं विष्णुजनन्यै नमः ओं ब्रह्माजनन्यै नमः ओं गणेशनन्यै नमः शक्त्यै नमः कुमारजनन्यै नमः शुभायै नमः ओं शुभप्रदायै नमः ओं भगवत्यै नमः भक्ताभीष्टप्रदायिन्यै नमः ओं भवरोगहरायै नमः भव्यायै नमः ओं शुभ्रायै नमः ओं परममङ्गलायै नमः ओं भवान्यै नमः ओं चञ्चलायै नमः ओं गौर्यै नमः ओं चारचन्द्रगदाधरायै नमः ओं विशालाक्षी नमः विश्वमात्रे नमः विश्वविद्यायै नमः ओं विलासिन्यै नमः ओं आर्यायै नमः ओं कल्याणनिलयायै नमः ओं रुद्राण्यै नमः ओं कमलासनायै नमः शुभप्रदायै नमः ओं शुभावर्ताय नमः ओं वृत्तवीरवयोधरायै नमः ओं अम्भायै नमः ओं संहारोधन्यै नमः ओं मृडान्यै नमः ओं सर्वमङ्गलायै नमः विष्णुसंसेवितायै नमः सिद्ध्यै नमः ओं ब्रह्माण्यै नमः ओं सुरसेवितायै नमः ओं परमानन्दायै नमः ओं शान्त्यै नमः ओं परमानन्दरूपिण्यै नमः ओं परमानन्दजनन्यै नमः ओं परायै नमः ओं आनन्दप्रदायिन्यै नमः ओं परोपकारप्रदायै नमः ओं परमायै नमः ओं भक्तवत्सलायै नमः ओं पूर्णचन्द्रामोदनायै नमः ओं पूर्णचन्द्रनिशुम्भकायै नमः विभांसकायै नमः शुभलक्षणसम्पन्नायै नमः शुभानन्दगुणार्णवाय नमः ओं शुभसौभाग्यनिलयाय नमः ओं सुमदायै नमः रतिप्रियायै नमः चण्डिकायै नमः चण्डमदन्यै नमः ओं चण्डदर्भनिवारण्यै नमः ओं मार्तण्डनयनायै नमः ओं साध्यै नमः ओं चन्द्राग्निनयनायै नमः सद्यै नमः ओं पुण्डरीकहरायै नमः पूर्णायै नमः ओं पुण्यधायै नमः पुण्यरूपिण्यै नमः ओं मायातीतायै नमः ओं श्रेष्ठमायायै नमः ओं श्रेष्ठधर्मायै नमः ओं आत्मवन्दितायै नमः ओं सृष्टियै नमः ओं शङ्करहितायै नमः ओं सृष्टिहेतवे नमः ओं कवर्धन्यै नमः ओं निशारोगायै नमः ओं शूलहस्तायै नमः ओं स्थितिसंहारकारिण्यै नमः मन्दस्मितायै नमः स्कन्दमात्रे नमः ओं शुचिसिद्धाय नमः ओं निस्तुतायै नमः ओं महाभगवत्यै नमः दक्षायै नमः दक्षाद्रुनाशिन्यै नमः सर्ववर्तदात्रे नमः सर्वार्थधात्रे नमः सावित्र्यै नमः सदाशिवकुटुम्बिन्यै नमः नित्यसुन्दरसर्वाङ्गियायै नमः ओं सच्चिदानन्दरक्षणायै नमः श्रीमते अन्नपूर्णेश्वर्यै नमः अष्टोत्तर कुङ्कुमार्चनपूजां समर्पयामि। महाविष्णवे नमः श्री अन्नपूर्णेश्वर्यै नमः। फलम् अमृतफलं महानिवेद्यं निवेदयामि। ओम सर्वस्याप्ते सर्वसिद्धे सर्वमेव देनाः प्नोति सर्वं वेदि महाविष्णवे नमः श्री महा अन्नपूर्णेश्वरी नमः। कर्पूरारति महादीपं नीराजनानन्तरम् आचमनीयं समर्पय रक्षां धारयामि प्रार्थनान् समर्पयामि। कर्पूरवतीं वा वाटपुत्रं वा ఇవమ్మా ఓం கிணத்து சாதனம் அந்த கிணத்து எடுத்து வச்சு முன்னாடி இருக்கிற கிணத்து இதெல்லாம் விட்டுவோம் அக்ஷதை போட்டணும். அந்த பாத்திரத்தை போகிற இறங்கி அந்த சொன்னோம் வச்சுட்டு அந்த கிணத்து எல்லாத்தையும் கரண்டையை நிறுத்தி வச்சுக்கணும். ரெண்டு பக்கமும் இல்லை அப்படியே அடியே வச்சுக்கணும். தோஷம் பண்ணணும். இல்லை இது இது எதுவுமே என்ன தோஷம் பண்ணணும். புரோட்சணை ஜலேனா திருப்பிரபிரிட்சியா 3 தடவை புரோட்சணம் பண்ணுறேன்னா அந்த நடுப்புற ஒரு கிணறு பாருங்க, அதை எடுத்து வச்சுங்க. ஆமாம், நடுப்புற அது சின்னது இங்கே ஏற்றாப்பு இல்லைன்னா திருப்ப வச்சுக்கணும். இதை எடுத்து வச்சுக்கணும். அக்ஷதை போடணும், ஜலம் விடணும். ஓம் समं प्राणेन कृत्वा போகிறே இறங்கோ அதில் மாதிரி போகிறே அப்படியே கையில் தூக்கும் கையில் தூக்கும் समं प्राणेन कृत्वा उत्तरेण अग्निं दर्भेषु साधि அந்த பக்கம் வச்சுருங்க. இது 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 அது மேலே இருங்கோ. ஆமாம், அந்த இதை எடுத்துருங்க, கூச்சத்தை எடுத்துருங்க, இதில் வச்சுருங்க கூச்சம், அது அக்ஷதை எடுத்துருங்க. வருணாய நமः सकलाराधनैः स्वर्क्षितं போட்டுருவோம். அஸ்மின்னே இன்னொன்று அக்ஷரம் எடுத்துருவோம். होमकर्मणि ब्रह्माणं वां वृणे ब्रह्मणे नमः सकलाराधनैः स्वर्चितम्. சின்ன விட்டுருங்க ஒன்று. ஆஜ்யம் விட்டுருங்கன்னா இதை எடுத்துங்க, மறுபடியும் போக வரையிறீங்களோ திருப்பதியே கிருத்வா அதை அப்படி வச்சுங்க, அப்படியே வச்சுங்க. அப்படியே தொட்டுங்க, இடதுலையே சுற்றுங்க, அப்படியே சேர்த்து சுற்றுங்க, அந்த கையில் வாங்கிக்கோ. पुनः दर्भेणास्तीर्य प्रक्षद्य प्रक्षाल्य अंगारं प्रत्युगाहारं त्रिभुजा ओहरेरंगो पत्रग्रन्थि उन्मुच्य இது पत्रग्रन्थि उन्मुच्य ஜலத்தொட்டு உள்ள வச்சுருவோம். பிராரக்னோ பிரஹரதி அவத்துட்டு ஜலத்தொட்டு உள்ள வச்சுருவோம். பிராரக்னோ பிரஹரதி ஏன ஜுஹோதி ரெண்டு கரண்ட் எடுத்துங்க, கையில் இடது கையில் வச்சுங்க, அக்னியில் காமிங்கோ, ரெண்டு கையிலும் வச்சுருந்தோம்னு அக்னியில் காமிங்கோ, இதை தொடங்கோ மூளையில மூணு தடவை அதே மாதிரி மறுபடியும் காமிங்கோ, மறுபடியும் தொடங்கோ. दर्भग्नि संस्पृश्य अग्नो प्रहरति प्रदीन परिधि कोण அந்த கோணம் வச்சுக்கோ. அந்த परिधीन परिदधाति स्तविष्टो मध्यमः अनीयान् त्रागीयान् दक्षिणार्थः अन्विष्टो हविष्टो उत्तरार्थः प्रथमध्यमं परिधिमुपस्पृश्य आघारसमितो ऊर्ध्वग्रो दक्षिणाग्रो विधाय उत्तरमादधादि अध्ययनं मन्यस्व अध्ययनं मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविद प्रसूवा अग्नेः ध्यानं कुर्यात् चत्वारि शृङ्गात्रियोऽस्य देवपादाद्ये शीर्षतस्तासोऽस्य त्रितो भद्रार्षभो रौरवीति महादेवागमत्यागमावेशायशै देवः प्रजोणजार्वाः पूर्वो हि जातः सयोर्भ्यः अन्तवासविजाने मानसनिश्रवणः प्रत्यमुखात्सुति सुतमुखः प्रामुखो देव हे अग्ने अभिमुखो भव। इंद्राय नमः, अग्ने नमः, यमाय नमः, निरुत्यै नमः, वरुणाय नमः, वायवे नमः, सोमाय नमः, ईशानाय नमः, अग्नये नमः, आत्मने नमः, सर्वेभ्यः ब्राह्मणेभ्यो नमः। इदं कट्टि इदम् अस्मिन्ने अस्मिन्ने होमकर्मणि ब्रह्मण् इद्ममादास्य ब्रह्मण् इद्ममादास्य ओमादत्स्व प्रजापति मनसाध्यायन् उत्तरं सर्वमादद दक्षिणामुखं पराशं ऋषं सद्यः मुच्च प्रजापतय स्वाहा प्रजापतय इदं नमः प्रधान द्रव्याज्यं गृहीत्वा दक्षिणं परिसन्धिपदस्य होमं स्वाहा इंद्राय नमः अग्नये स्वाहा इंद्राय अग्नये नमः सोमाय स्वाहा सोमाय नमः संकल्प प्रभृति एतक्षणपर्यन्तं मध्ये सभासन्तोष प्रायश्चित्तार्थं सर्वप्रायश्चित्तं भोक्ष्यामि। ओं भूर्भुव सुव स्वाहा। अस्मिन् अस्मिन् अग्नौ यश्चन्तमा ऋषभो ऋषभस्वरूपाः अतिथेन मन्यस्व यश्चन्तमा ऋषभो स्वरूपाध्ययन मन्यस्व छन्दोभ्य अमृताः सम्बभूव अध्ययन मन्यस्व समेन्द्रो मेधया विश्वतो सरस्वती मन्यस्व अमृत सदैव बाणो भूयासं देवसुतप्रासो वा ओम अग्निमुखान्तं कृत्वा अग्नये स्वाहा अग्नि तन्नो मा सोमाय स्वाहा सोमाय तन्नो मा मध्ये ओम अन्नपूर्णेश्वर्यै नमः। अन्नपूर्णावहन्ति महामन्त्रस्य महादशर्विषये महाविराट् छन्दः अन्नपूर्णा भगवती भवानी देवतां बीजं ह्रीं शक्तिः ह्रीं कीलकं मम समस्तपापक्षय पुरस्सरं अन्नसुवृद्ध्यर्थे ज्ञानवैराग्यसिद्ध्यर्थे समस्तकार्यानुकूलसिद्ध्यर्थे समस्तदोषनिवृत्त्यर्थे अन्न समृद्ध्यर्थे महाहोमम् आवहन्ति अन्नपूर्णाहोमं विनियोगः। शुचिमादाय ओम हां अग्ने स्वाहा। अग्निमभिगावम अन्नं हविमभिगार्य आवहन्ति उदन्वानां कुष्ठाभ्यान्नमः कुर्वाणाचिरमात्मना तर्जनीभ्यान्नमासागुममुखवश्चरुद्वाभ्यान्नमः अन्नपाणे सर्वदानामिकाभ्यान्नमः ततो मे श्रेमावः कनिष्ठिकाभ्यान्नमः ववसां वसुभिः स्वाहा कडलवृष्टाभ्यान्नमः आवहन्ति उदन्वाना हृदयाय नमः कुर्वाणाचिरमात्मना द्रसे स्वाहा वासागुं चमगावश्चास्काय वषट् अन्नपाणे सर्वदाकोचाय हुं ततो मे श्रेमावः नेत्रत्रया विलोमसां वसुभिः स्वाहा अस्त्राय वडगुर्भोसरं दिग्बन्धः ध्यानम् अर्काभापूर्णां वरदनोः आनन्दपूर्णानुनामः मुक्ताहारे गुणितां कुजवरां नम्रां सुकाञ्ची सकाञ्चे गुणां देवीन्दुभिरसान्नपूर्णदिगां तम्बोजर्वीकरां दायसङ्ग्रहणमात्रणेनां अम्बां प्रलम्बालकां ओमां महागणेन महा समस्तलोकचार पूजार्थे आवहन्ति होमे विनियोगां अन्नपूर्णेश्वर्यै नमः स्वाहा अन्नपूर्णाय तन्नो मा ओं गणानां त्वा गणपतिं वामहे कविं कवीनामवसरस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोदिभिश्चेतसादनम् ओं गं गणपति स्वाहा गणपति तन्नो मा ओं गणानां त्वा गणपतिं वामहे कविं कवीनामवसरस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोदिभिश्चेतसादनम् ओं गं गणपति स्वाहा गणपति तन्नो मा ओं गणानां त्वा गणपतिं वामहे कविं कवीनामवसरस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोदिभिश्चेतसादनम् गणपति स्वाहा ओं गणपति तन्नो मा ओं शरीरं मे वजर्षणं स्वाहा अन्नपूर्णाय तन्नो मा जिह्वा मे मधुमत्तमा स्वाहा अन्नपूर्णाय तन्नो मा कर्णाभ्यां परिश्रमं स्वाहा अन्नपूर्णाय तन्नो मा ब्रह्मणः कोशोऽसि मेधया बीजः स्वाहा अन्नपूर्णाय तन्नो मा ओं श्रुतं मे गोपाय इति प्रार्थनां कुर्यात्। आवहन्ति उदन्वाना कुर्वाणा चिरमात्मनः वासागुं शुभगावश्चान्नपाणे सर्वदा स्वाहा अन्नपूर्णाय भवानि तन्नो मा आवहन्ति उदन्वाना कुर्वाणा चिरमात्मनः वासागुं शुभगावश्चान्नपाणे सर्वदा ततो मे श्रेमावह स्वाहा अन्नपूर्णाय भवानि तन्नो मा आवहन्ति उदन्वाना कुर्वाणा चिरमात्मनः वासागुं शुभगावश्चान्नपाणे सर्वदा ततो मे श्रेमावह लोमसां पशुभिः स्वाहा अन्नपूर्णाय भवानि तन्नो मा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा समायन्तु ब्रह्मचारिणः स्वाहा अन्नपूर्णाय भवानि तन्नो मा यशो जनेशानि स्वाहा अन्नपूर्णाय भवानि तन्नो मा श्रेयान् शिशोषानि स्वाहा अन्नपूर्णाय भवानि तन्नो मा सम्भावकप्रविशानि स्वाहा अन्नपूर्णाय भवानि तन्नो मा समावकप्रविश स्वाहा अन्नपूर्णाय भवानि तन्नो मा तस्मिन् सहस्रसागे नवगाहं देवृजे स्वाहा अन्नपूर्णायै भवान्यै तन्नो मा यदा प्रवदायन्ति यदा मासामहर्जनम् एवं मा श्रीमावः एवं मां ब्रह्मचारिणः दादरायं सर्वदा स्वाहा अन्नपूर्णाय भवान्यै तन्नो मा आवहन्ति उदन्वाना कुर्वाणा चिरमात्मनः वासागुं शुभगावश्च अन्नपाणे सर्वदा ततो मे श्रेमावः सोमसां पशुभिः स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा धमायन्तु ब्रह्मचारिणः स्वाहा यशोजनेशानि स्वाहा श्रेयान् शिशोषाणि स्वाहा त्वम्बावकप्रविशानि स्वाहा समाभकप्रविश स्वाहा तस्मिन् सहस्रसागे नवगाहं तैमृजे स्वाहा यदा प्रवदायन्ति यथा मासामहर्जनम् एवं मां ब्रह्मचारिणः दादरायं सर्वदा स्वाहा पृथिवेशोऽसि प्रमावाहि प्रमावद्यस्व स्वाहा अन्नपूर्णाय भवान्यै तन्नो मा आवहन्ति उदन्वाना कुर्वाणा क्षीरमात्मनः वासागुं शुभगावश्च अन्नपाने सर्वसा। अन्नवाणे सर्वदा स्वाहाः अन्नपूर्णाय भवान्निधन्नोम आवहन्ति उदन्वानां कुर्वाणाचीरमात्मनः वासागुं सुमदावश्च अन्नबाणे च सर्वसा ततो मे श्रीमावह स्वाहा अन्नपूर्णाय भवान्निधन्नोम आवहन्ति उदन्वानां कुर्वाणाचीरमात्मनः वासागुं सुमदावश्च अन्नबाणे च सर्वसा ततो मे श्रीमावह सोमसां पशुभिः स्वाहा अन्नपूर्णाय भवान्निधन्नोम मामायन्तु ब्रह्मजान स्वाहा विमायन्तु ब्रह्मजान स्वाहा रमायन्तु ब्रह्मजान स्वाहा सब्धमायन्तु ब्रह्मजान स्वाहा समायन्तु ब्रह्मजान स्वाहा अन्नपूर्णाय भवान्निधन्नोम यशोजनेशानि स्वाहा अन्नपूर्णाय भवान्निधन्नोम श्रेयानशिशोषानि स्वाहा अन्नपूर्णाय भवान्निधन्नोम तुम्बावकप्रविशानि स्वाहा अन्नपूर्णाय भवान्निधन्नोम समावकप्रविश स्वाहा अन्नपूर्णाय भवान्निधन्नोम तस्मिन् सहस्रसारे सुमवाहं तयुर्जे स्वाहा अन्नपूर्णाय भवान्निधन्नोम यदा मासावह यदा प्रवधायन्ति यदा मासावहजनं यमं वा ब्रह्मचारिणः दातरायं सर्वदा स्वाहा अन्नपूर्णाय भवान्निधन्नोम आवहन्ति उदन्वानां कुर्वाणाचीरमात्मनः वासागुं सुमगावश्च अन्नपाणे सर्वदा ततो मे श्रेमावह रोमसां पशुभिः स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा रमायन्तु ब्रह्मचारिणः स्वाहा धमायन्तु ब्रह्मचारिणः स्वाहा समायन्तु ब्रह्मचारिणः स्वाहा यशोजनेशानि स्वाहा श्रेयानशिशोषानि स्वाहा त्वम्बावकप्रविशानि स्वाहा समावकप्रविश स्वाहा तस्मिन् सहस्रसागे नवगाहं तैवृजे स्वाहा यदा प्रवधायन्ति यदा मासामहद्दिनं एवं वां ब्रह्मचारिणः दातरायं सर्वदा स्वाहा प्रविधिवेशोऽसि प्रमावाहि प्रमावद्यस्व स्वाहा अन्नपूर्णाय भवान्निधन्नोम ॐ आवहन्ति उदन्वाना कुर्वाणाचीरमात्मनः वासागुं सुमगावश्च अन्नपाणे च सर्वदा स्वाहा अन्नपूर्णाय भवान्निधन्नोम आवहन्ति उदन्वाना कुर्वाणाचीरमात्मनः वासागुं सुमगावश्च अन्नपाणे च सर्वदा ततो मे श्रीमावह स्वाहा अन्नपूर्णाय भवान्निधन्नोम आवहन्ति उदन्वाना कुर्वाणाचीरमात्मनः वासागुं सुमगावश्च अन्नपाणे सर्वदा ततो मे श्रीमावह रोमसां पशुभिः स्वाहा अन्नपूर्णाय भवान्निधन्नोम आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा धमायन्तु ब्रह्मचारिणः स्वाहा समायन्तु ब्रह्मचारिणः स्वाहा अन्नपूर्णाय भवान्निधन्नोम यशोजनेशानि स्वाहा अन्नपूर्णाय भवान्निधन्नोम श्रेयानशिशोषानि स्वाहा अन्नपूर्णाय भवान्निधन्नोम तुम्बावकप्रविशानि स्वाहा अन्नपूर्णाय भवान्निधन्नोम समावकप्रविश स्वाहा अन्नपूर्णाय भवान्निधन्नोम तस्मिन् सहस्रसागे नवगाहं तैवृजे स्वाहा अन्नपूर्णाय भवान्निधन्नोम यदा प्रवदायन्ति यथा मासामहजनं एवं वा ब्रह्मचारिणः दातरायं सर्वदा स्वाहा अन्नपूर्णाय भवान्निधन्नोम आवहन्ति उदन्वाना कुर्वाणाचीरमात्मनः वासागुं सुमगावश्च अन्नपाणे च सर्वदा ततो मे श्रेमावह लोमसां पशुभिः स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा समायन्तु ब्रह्मचारिणः स्वाहा यशोजनेशानि स्वाहा श्रेयानशिशोषानि स्वाहा त्वम्बावकप्रविशानि स्वाहा समावकप्रविश स्वाहा तस्मिन् सहस्रसागे नवगाहं तैवृजे स्वाहा यदा प्रवधायन्ति यदा मासामहगिरं एवं वां ब्रह्मचारिणः दातरायं सर्वदा स्वाहा अन्नपूर्णाय भवान्निधन् आवहन्ति तत्प्रवेशो ब्रह्मावाहि प्रभावद्यस्य स्वाहा अन्नपूर्णायै भवान्यै इदन्न मम अस्मिन् महाविष्णुप्रीत्यर्थ समस्तकार्यानुबुध्यर्थे अस्मिन् महाविष्णुहोमं करिष्ये। ॐ ॐ ओम विष्णु अनुगम वीर्याणि प्रबोधय पार्थो निरजागं श्रियस्कभाय उत्तरकुसदस्तं विचक्रमान त्रेतोरुगायो विष्णोररणं विष्णोः पृष्ठं विष्णो स्कत्रेः विष्णो अग्रोमस वैष्णवस विष्णवे त्वा। स्वाहा महाविष्णवे तन्नो मां तस्य प्रेमावगादो अस्यां सर्व यत्र देवो वदेव वदन्ति वृक्रमसेवन्तिरुक्तां विष्णोः पदे परमे वत्स उत्सः ॐ महाविष्णवे स्वाहा महाविष्णवे तन्नो मां प्रतदुष्णस्तवदाय विद्यायां भृगोण भीमकुचरोयुष्टाः यश्च अधिक्षेन्द्रगुणाय स्वाहा स्वाहा महाविष्णवे तन्नो मां पर्वमात्रया तन्वावृदेन न देव हित्वं अनुश्रमन्ते उपेदे विद्मरजसि पृथिव्यां विष्णोदेवत्वं परमत्स्य स्वाहा महाविष्णवे तन्नो मां विचक्रमे पृथिवीमेष एदां क्षेत्रस्य विष्णुरुद्राज ध्रुवस्य किरयोजनः वृक्षितकं सुजनिमाचकार ॐ विष्णवे स्वाहा तिर्देव पृथिवीमेष एतां विचक्रमे सदक्षरं हित्वा विष्णुरचितवत्सवीर्यान् तेषागुङ्गस्य स्तवरस्य नाम ॐ विष्णवे स्वाहा विष्णवे तन्नो मां ॐ अतो देवावन्तिरणो विष्णुचक्रमे पृथिव्यारसामाभिः यथविष्णुचक्रमे त्रेधानि देवतं सम्मूढपश्यभागं सुरे स्वाहा विष्णवे तन्नो मां त्रीणि पदा विचक्रमे विष्णोर्गोपा अधाभ्यः ततो धर्माणि साधनेन विष्णो कर्माणि पदस्य पदे वृदानि वस्वसे इन्द्रस्य युज्य सखा वमान् विष्णवे स्वाहा विष्णवे तन्नो मां तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिव्येव चक्षुराततं तद्विभ्रासो विपश्यन्तो जागृद्वां सरसं ददे विष्णो यत् परमं पदं स्वाहा विष्णवे तन्नो मां पर्याहत्यानन्तराय सर्वस्तोपोधिराजरुद्रमोपर्भवति सर्वस्याप्ति सर्वसुजित्ते सर्वमेव तेनाः प्नोति सर्वं यजते ॐ विष्णवे स्वाहा विष्णवे तन्नो मां। ॐ विष्णवे स्वाहा ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्ताम् अत्यतिष्ठदशाङ्गुलं विष्णवे स्वाहा पुरुष एवेदकं सर्वं यद्भूतं यश्च भव्यं उतामृतस्तस्येशानः यतन्नेनातिरोहति विष्णवे स्वाहा एतावानस्य महिमा अधोऽध्यायागिश्च पुरुषः पादोः विश्वा भूतानि त्रिपादस्यावृदन्तवे स्वाहा विष्णवे स्वाहा विष्णवे तन्नो मां त्रिपादोर्धवते क्रूरः पादोः स्नेहाववात् पुनः ततो विश्वं व्यक्रामते ॐ विष्णवे स्वाहा विष्णवे तन्नो मां शासनानि सने अभि तस्मात् विराट जायत विराजोऽधिपुरुषः स जातोऽत्यर्चत विष्णवे स्वाहा विष्णवे तन्नो मां पश्चाद्भूमिमतो पुनः यत्पुरुषेण हविषाः देवादिज्ञपदं वद वसन्तोऽस्यासीताभ्यं विष्णवे स्वाहा विष्णवे तन्नो मां ग्रीष्मयज्ञस्तरद्धविः सप्तास्यासन्परजयः त्रिसप्तसंहृताः देवा यज्ञधन्वानाः विष्णवे स्वाहा विष्णवे तन्नो मां अभद्रं पुरुषं वसुं तं यज्ञं परिषि प्रवक्षन् पुरुषं जातमकृतः तेन देवाय यजन्ता विष्णवे स्वाहा विष्णवे तन्नो मां साध्यार्षयस्ते तस्मात् जिज्ञासरोगः सम्प्रतं पृषदाद्यं वसुविष्टाश्चक्रे वा यज्ञानि विष्णवे स्वाहा विष्णवे तन्नो मां आरण्यान् ग्राम्याश्चये तस्मात् जिज्ञासरोगः ऋचस्सामानि छन्दागुजगिरे तस्मात् ॐ विष्णवे स्वाहा विष्णवे तन्नो मां यजस्तस्मात् जायत तस्मादस्वाजायन्त एके च भयार्थः हावगजगिरे तस्मात् विष्णवे स्वाहा विष्णवे तन्नो मां तस्मात् जाता जावयः यत्पुरुषं यदुः कथिताव्यकल्पयन् मुखं चमस्य कौभावो विष्णवे स्वाहा विष्णवे तन्नो मां कावो रूपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः पूर्वतदस्य यद्विषः विष्णवे स्वाहा विष्णवे तन्नो मां पद्भ्यागुं शूद्रो जायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च विष्णवे स्वाहा विष्णवे तन्नो मां प्राणाद् वायुरजायत नाभ्या आसीत् अन्तरिक्षं श्रीष्णोऽद्यो समवर्धत पद्भ्यां मूर्तिश्रोत्रात् विष्णवे स्वाहा विष्णवे तन्नो मां तथा लोकात्मकल्पयन् वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्रधीरः विष्णवे स्वाहा विष्णवे तन्नो मां नामानि कृत्वा वदन् निधास्ते धाता पुरस्तादमुदा जठारा। चक्रप्रविद्वान् प्रतिदत्तदस्रः तमेव विद्वान् अमृत इह भवति। विष्णवे स्वाहा विष्णवे तन्नो मां नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमेकं तदेवाः तानि धर्माणि प्रथमान्यासन् ते गणागं महिमानः सृजन्ते यत्र पूर्वे साध्यासन्ति देवाः। विष्णवे स्वाहा विष्णवे तन्नो माम् अद्य सम्भूत पृथिवीरसाश्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टावृतद्रूपमेति तत्पुरुषस्य समाजानमग्रे। विष्णवे स्वाहा विष्णवे तन्नो माम् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यपन्था विद्यते जनाय। विष्णवे स्वाहा विष्णवे तन्नो माम् प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा उजायते तस्य धीराः परिचानन्ति योनिं मरीचीनां पदमिष्टन्ति वेदसः। विष्णवे स्वाहा विष्णवे तन्नो माम् यो देवेभ्य आतपति यो देवानाहं पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे। विष्णवे स्वाहा विष्णवे तन्नो माम् ऋचं ब्राह्मं जनयन्तः देवा ब्रुवन् यस्यैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसेः। विष्णवे स्वाहा विष्णवे तन्नो माम् ह्रीश्च ते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् असिनव्याप्तम् इष्ठं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा। ॐ विष्णवे स्वाहा विष्णवे तन्नो माम् सकसशीर्षं देवं विश्वाक्षं विश्वसम्भुवं विश्वन्नारायणं देवम् अक्षरं परमं पदं। विष्णवे स्वाहा विष्णवे तन्नो माम् विश्वतः परमां नित्यं विश्वन्नारायणं हरिं विश्वमेवेदपुरुषद्विशोपजीवति विश्वस्यास्मे शाश्वतं सोमस्तुतं। विष्णवे स्वाहा विष्णवे तन्नो माम् नारायणं महाज्ञेयम्। नारायण महाज्ञेयं विश्वात्मानं परायं नारायणपरो ज्योतिरात्मा नारायणपरः। विष्णवे स्वाहा विष्णवे तन्नो माम् नारायण परं ब्रह्म तत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः। विष्णवे स्वाहा विष्णवे तन्नो माम् यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयते पिब अन्तर्बहिश्च सर्वं व्याप्य नारायणस्थितः। विष्णवे स्वाहा विष्णवे तन्नो माम् अनन्तमव्ययं कविगुं समुद्रेन्तं विशतं पद्मकोशप्रतीकासमुदयं चाभ्यतोऽङ्गं। विष्णवे स्वाहा विष्णवे तन्नो माम् अतो निष्ठ्यावृतस्यान्तेनाभ्यां प्रतिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत्। विष्णवे स्वाहा विष्णवे तन्नो माम् सन्ततकं शिलाविस्तुतं भक्त्या कोत्सन्निभं तस्यान्तः सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं। विष्णवे स्वाहा विष्णवे तन्नो माम् तस्य मध्ये महानग्ने विश्वार्चे विश्वतोमुखः सोऽग्रगोपेन तिष्ठन्नाहारवजरकविः। विष्णवे स्वाहा विष्णवे तन्नो माम् हृदयबोधपदस्याय अस्मेऽर्थसन्ततां सन्तापयति सन्देहमापादसर्वमुक्तकः। विष्णवे स्वाहा विष्णवे तन्नो माम् तस्य मध्यां महानग्नम तस्य मध्ये वह्निशिखा अनियोर्द्वाविवस्थितः नीलतो एतमध्यास्तान् विष्णवे स्वाहा विष्णवे तन्नो माम् नीवारसूरवत्तन्वी पीतावाः सत्यरूपमां तस्या शिखाय मध्ये परमात्मा विवस्थितः। विष्णवे स्वाहा विष्णवे तन्नो माम् स ब्रह्म स शिवः स हरिश्रेन्द्रस्रोक्षर परमस्वराट्। ॐ विष्णवे स्वाहा विष्णवे तन्नो माम् तदगं सत्यं परं ब्रह्म पुरुषं कृष्णमिङ्गलम् ऊर्ध्वरे तमिरूपाक्षं विश्वरूपाय वै नमो नमः। विष्णवे स्वाहा विष्णवे तन्नो माम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। विष्णवे स्वाहा विष्णवे तन्नो माम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। विष्णवे तन्नो माम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। विष्णवे तन्नो माम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। विष्णवे तन्नो माम् अच्युताय स्वाहा। ॐ अनन्ताय स्वाहा। ॐ गोविन्दाय स्वाहा। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। ॐ गोविन्दाय स्वाहा। ॐ विष्णवे स्वाहा। ॐ मधुसूदनाय स्वाहा। ॐ त्रिविक्रमाय स्वाहा। ॐ वामनाय स्वाहा। ॐ श्रीधराय स्वाहा। ॐ श्रीदेशाय स्वाहा। पद्मनाभाय स्वाहा। ॐ दामोदराय स्वाहा। ॐ श्री महाविष्णवे स्वाहा। महाविष्णव इदं नमः। ॐ गौरी विमाय श्रीलालक्षत्रेकपति द्विपति सा चतुष्पति अष्टापति नवपति बभूषि सहस्राः अक्षरा परमेभ्यो वन्ये। ॐ पूर्णाहुतिरुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति सप्तदे अग्निसप्त सप्तदिक्पादत्रये। ओम प्राणानायुम्या अस्मिन् कर्मणि अभिज्ञात प्रायश्चित्तानि भोष्ये अनाज्ञातविदाज्ञातं यज्ञस्य कृते मतो अग्निदुर्गल्प्यादुर्गता स्वाहा अग्निदन्नमा पुरुषमिदो यज्ञः यज्ञपुरुषमिदः अग्निदुर्गल्प्यादुर्गता स्वाहा अग्निदन्नमा यत्त्वा रत्ना मनसाधीन्द्रक्षाणा यज्ञस्य वर्गस्य मुण्डार्थः अग्निष्टोदारुजानयुक्तो देवानां ऋतुसोजादि स्वाहा अग्नय इतन्न मम ओं भू स्वाहा अग्निदन्नमा भो स्वाहा वायुदन्नमा स्वाहा सूर्याय नमः ओं भूर्भुवस्व स्वाहा प्रजापतय इदं नमः श्री विष्णवे स्वाहा विष्णवे परमात्मने इदं नमः नमो रुद्राय पशुपतये स्वाहा रुद्राय पशुपतये इदं नमः सप्तदे अग्ने सप्तदे अग्ने सप्त सप्त सप्तदे अग्ने सप्त सप्त विपात्राणि सप्तधाम प्रियाणि सप्तहोत्राः सप्तहोत्राः सप्तधात्राजन्ति सप्तयोनि प्रणसा कृतेन स्वाहा सप्तदे अग्ने सप्त प्रियाणि सप्तहोत्राः सप्तधात्राजन्ति सप्तयोनिरामनस्वा कृतेन स्वाहा अग्ने सप्तपदेतन् मम किं वच्चुमो आद्यस्थालिमुत्तरतो निधाय प्राणानायम्या प्राणानायम्या अर्धेन मुगस्ताः अनुपतेन मुगस्ताः सरस्वतेन मुगस्ताः देवसुदप्रासावि स्वाहा वरुणाय नमः अक्षरत्वम वरुणाय नमः அந்த சொல்லி சகலாராதனை சுவர்ச்சிதம் அந்த இடத்துக்கு வச்சு ஏற்ற வச்சுங்க. ஆமாம் இது ஓரமாக வச்சுருக்கோம். இந்த ஜலம் சொல்லுங்க தஸ்மின் ஜலம் கிஞ்சித் பிராட்சியாம் அது கையிலேருந்து प्राच्यां दक्षिणायां प्रतीच्याम् उदीच्याम् அதிலே ஊர்த்வாயாம் வழக்கு சாச்சிட்டு நீங்கள் போஷம் பண்ணுங்க அவளை போஷம் பண்ணுங்க கீழே கீழே ஜலத்தில் கீழே சாச்சி ஜலத்தில் போஷம் நீங்கள் போஷம் பண்ணுவோம் குழந்தைகள் போஷம் பண்ணுவோம் அவளை சாதம் பண்ணுவோம் ஆத்மானம் புரோட்சயேத அக்ஷதத்துவம் பிரம்மண்ண பரந்தே ததாமி பிரம்மணே நமः सकलाराधनैः सुरक्षितं स्वाहा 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 अग्नेः उपस्थानं करिष्ये अग्नेनयः सुपताराये अस्मान् विश्वान् देवयुना विद्वान् युज्यसुराणोमेन ज्येष्ठान् देवमुक्तिविधेम अग्नये नमः समस्तोपजालार्थोऽपि नमस्कारं मणिः नमस्ते गार्हपत्याय नमस्ते क्षाग्ने नमाहवलियाय महावैद्ये नमो नमः प्रार्थया तदस्य कर्मणः यदस्य कर्मणः न्यूनमिहाकरं लक्ष्मीद्वारं सर्वस्य स्वाहा अग्ने अग्नये शिष्टकृते स्वाहा अग्नये शिष्टकृते स्वाहा परिध्यञ्जनं परिध्यञ्जनं परिधिप्रहरणम् मध्यम प्रतिमूर्ति परिपरिहरयानो अग्नो प्रहरण द्रव्याण प्रसुरं जुहोति स्वाहा ये वचन जरूर नहीं पाते कितने लक्षण अग्रम मध्यम मूलम अग्रम मध्यम मूलम अग्रम मध्यम मूलम இதுக்கு ஃபர்ஸ்ட் अग्रम मध्यम मूलम अग्रम मध्यम मूलम अग्रम मध्यम मूलम ஒண்ணு கையில வச்சுங்க ஒண்ணு எடுத்து தலையில வச்சுங்க முடிச்சு தலையில வச்சுங்க சரியா ஆமாம் அப்படி வச்சுங்க அப்புறம் பிரகரண கையை அப்படி சரியாக தொட்டுங்க எடுத்து வச்சுங்க கொஞ்சம் நெய் இருக்காங்க இது வந்து கொஞ்சம். वसुभ्यः रुद्रेभ्यः आदित्येभ्यः सर्गस्रावेभ्यः स्वाहा। रघुपासुभ्यः स्वाहा। पूर्वस्व स्वाहा। प्रजापतिय इतन्न मम கீழே முதல்ல ನಮಸ್ಕಾರ ಆಗ್ತದೆ. ಓಂ ಗ್ರಹಸ್ಥಾಮಕ್ಷತ್ರವೃತ ಗ್ರಹಸ್ಥಾಮಕ್ಷತ್ರವೃದ್ಧವಶ್ಮಿಯಂ ತೃಷ್ಟುಭೋಜ ಸ್ಮೃತ ಉಗ್ರವೀರಂ ತ್ರಸ್ತೋಮೇನ ಉದ್ದೇಶನ ಉದ್ಯಮಿತಂ ವಾದೇನ ಅಮ್ಮ ನೈವೇದ್ಯ ಅಮ್ಮ நீங்கள் தூங்க வாழ்க்கை போடுங்க. ಧೂಪದೀಪಾರ್ಥಂ ಅಕ್ಷದಾನ್ அந்த பிரார்த்தனை வச்சுட்டு ஜலந்தலிங்க தம்பி வச்சுருமா. ओम भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं सत्येन वर्षिष्यामि अमृतो तस्रमसि। प्राणाय स्वाहा। अपानाय स्वाहा। व्यानाय स्वाहा। उदानाय स्वाहा। समानाय स्वाहा। ब्रह्मणे स्वाहा। ब्रह्मणे महात्मामृताय अमृतोपस्रमसि। अन्नपूर्णेश्वरी महालक्ष्मी महावायुदाभ्य सर्वाभिवेद वरुणाय नमः। महाविष्णवे नमः। सर्वमन्नं महानिवेद्य निवेदयामि। निवेदनानन्तरम् आचमनीयं स्वप्रकारे पुष्पं எழுந்துங்க பிரார்த்தனை பண்ணிங்கோ. யோகா புஷ்பம் வேதா புஷ்பவான் பிரஜாவான் வசுமான் பவதி. சந்திரமாவாபா புஷ்பம் புஷ்பவான் பிரஜாவான் வசுமான் பவதி. ஏவம் வேதா யோபாம் ஆயதனம் வேதா ஆயதனவான் பவதி. கௌரீபம் ஆயதனாத க்ஷத்ரேகபதி திபதேசாத் துஷ்பதி அஷ்டாபதி நோபதி மூர்ஜரசராட்சரா பரமேப்யோ வனிதகம் சத்யம் பரம் பிரம்மா புருஷம் கிருஷ்ணவிங்கலம் ஊர்ಧ್ವರೇதம் விரூபாட்சம் விஸ்வரூபாய வே நமோ நமः. நாராயணாய வித்மஹே वासुदेवाय तन्नो विष्णु प्रचोदयात्. विष्णु अनुकं वीर्याणि प्रबोधन्य पार्थिवाणि जागं श्रेयस्कवाय दुतरकं सदस्तं चक्रमान त्रेतोरुगायो विष्णोरराणं विष्णोः पृष्ठं विष्णो अस्नत्रयस्त्वा विष्णो अस्व विष्णो ध्रुवसि वैष्णव विष्णवे त्वा महाविष्णुवेन प्रसन्न वेङ्कटेश्वर प्रतिष्ठदेवताभ्यो कुलदेवताभ्यो महान्नपूर्णेश्वरी नमः. वरुणाय नमः. प्रजा पुष्पाञ्जलि समर्पयामि. समस्तोपचारोपचारान् समर्पयामि. यानि कानि च पापानि जन्मान्तरे कृतानि च तानि तानि विनश्यन्ति. प्रदक्षिणपदे पदे प्रकृष्टभावनासाय प्रकृष्टबलसिद्धये प्रदक्षिणं करोमि त्वां प्रसीद परमेश्वर परमेश्वरि. अन्यथा ऋणं नास्ति त्वमेव ऋणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष. महाविष्णोः सर्वदेवताभ्यां जलप्रदक्षिण नमस्कारान् समर्पयामि. समस्तोपचारपूजां समर्पयामि. ॐ देवीं वासमजनेन्द्र देवाः तां स्वरूपा पशववदन्ति भावाग्रे समुद्रं दुहाना धेनुर्वागस्मानुपदुःखदयितो सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणोति. ओं नारायणाय विद्महे वासुदेवाय तन्नो विष्णु प्रचोदयात्. सर्वस्याप्ते सर्वसजिते सर्वमेव वरुणाय नमः. श्रीमते महाअन्नपूर्णेश्वरी महाविष्णुवेन कर्पूर नीराजन नीराजनानन्तरमादेव सर्वे रक्षां धारयामि. प्रार्थनान् समर्पयामि. कर्पूरवत्तिङ्गो கீழே உட்கார்ந்து ओम यज्ञेन अग्निवचन्तु देवाः अक्षरविरत्नोतानि धर्माणि प्रथमान्यासन् ते गणागं यजमानसन्दे त्रपूर्वे साध्यासन्ति देवाः कलशस्थं वरुणम् अन्नपूर्णेश्वरी महालक्ष्मी महाविष्णु यथास्थानप्रतिष्ठापयामि. शोभनार्थक्षेमाय पूजाकाले पुनः आगमनाय च जगत्प्रोष्ठमणिङ्गो अपवित्र अपवित्रो वा ओम आयुरासाहस्ते सुप्रजास्तमासाहस्ते सजातवनस्यामासाहस्ते उत्तरां देवी यज्ञामासाहस्ते विश्वं प्रियमासाहस्ते यदनेन कविशासाहस्ते। तदस्य तदृद्यात् तदस्मै देवारासन्तां द्रुपदाद्विवेणुमुचानः छिन्नस्नाद्विमलादिव पूतं पवित्रेणैवाज्यम् आपसुन्धन्तमेन सह। मम अकालमुक्तिकरणं सद्व्याधिनिवारणं समस्तपापक्षयकरम् अन्नपूर्णेश्वरि महाविष्णुपादोदकं पावनं शुभम् अन्नपूर्णेश्वरि महाविष्णुपादोदकं कालमुक्तिकरणं सद्व्याधिनिवारणं अन्नपूर्णेश्वरि महाविष्णोः पादोदकं वर्णपादोदकं पावनं शुभं कालमुक्तिकरणं कर्णपादोदकं पावनं सुवर्णपादोदकं Remove your mask. I did it without removing your mask. இது பார்த்துட்டு அவசரமா அவசரமா வேண்டுமா இந்த நைவேத்தியம் நடத்தலாமா? கடற்கரை மூடி கொடுத்து ஆச்சரியம் நடத்தணும். कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि। ओम तत्सत् सर्वं श्री कृष्णार्पणमस्तु। श्री कृष्ण कृष्ण कृष्ण।